విశ్వనాథ పంచకస్తోత్రం. तरङ्गभङ्गशोभिगङ्गयाभिषिक्त पार्वती पदे पदं समस्तपापतापतारकं तव श्रये शिवाशुतोषलोकपाशमाशुनाश्रय प्रमत्तमत्तमोवृतं मनः प्रबोधय प्रभो नूतनोडसुन्दरी समानमण्डिताम्बुवं मन्दिरे विलेखितुं समुत्सुकं मनो मम व्यवाव्यगर्भगेहगर्तभूमिभागमायतं शङ्करः प्रकर्षति प्रदर्शय विक्रमं निजं विनिर्गताम्बुमेघवृन्दसुप्रभासहोदर श्मशानभस्मलोपिताङ्गसुन्दरं महेश्वरं चलद्भुजङ्गकङ्कणप्रजातरोमहर्षणं मुहुर्मुहुस्मरन्नुपैमि रोमहर्षणं वृषं नातिदूरतोग्रतः प्रसारितेन पाणिना भावुकैः कृतं जलार्चनं हि पूर्णकुम्भतः लालया प्रपूरितं शिशोर्मनोज्ञचुम्बनं मोदकं पितुर्यथा तथा विभाति निश्चयं निरन्तरं हृदङ्गणे विभासमानविग्रहं चिरन्तनं विभावयामि लिङ्गरूपिणं शिवं तनोतु लोकमङ्गलं दिशे च सत्पथं नृणां निजात्मभावजाग्रतो तदस्तु कारणं धृतं शोभने सिते शिवस्य माघमासिके दिने धेनुधूलिसंयुतेति पावने मुहूर्तके काशिकापुरादिनाथदर्शनं प्रपूजनं जातमद्यते कृपाभरेण चन्द्रशेखर दृष्टाकाशीति हर्षेण विश्वनाथस्य पञ्चकं शिवरात्रौ शिवायेदं बालचन्द्रेण निर्मितम्।